नमस्ते प्रिय प्रेक्षकाः। अत श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 35तमश्लोकः अहमत्र पठामि। यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। अतः श्लोकस्य पदच्छेदः यद् ज्ञात्वा न पुनः मोहम् एवं यास्यसि पाण्डव येन भूतानि अशेषेण द्रक्ष्यसि आत्मनि अथ मयि। अनन्तरं श्लोकस्य अन्वयः। भो पाण्डव यद् ज्ञात्वा पुनः एवं मोहं न यास्यसि अथ येन अशेषाणि भूतानि आत्मनि मयि च द्रक्ष्यसि। अन्ते श्लोकस्य सारांशश्च। गुरुपदेशात् लब्धज्ञानस्य प्रयोजनं श्लोकेऽस्मिन् भगवान् कृष्णः अर्जुनं प्रति उपदिशति। विविधप्रकारेण कृतगुरुशुश्रूषया तव ज्ञानसिद्धिः लभेत, अज्ञानं न प्राप्नोति च, चित्तशुद्ध्या परिपूर्णतया आत्मसान्निध्यं जायते। सकलसृष्टिवर्गाणां परमात्मनि मयि अपि तं परमात्मानं त्वयि अपि तं प्रत्यक्षतया पश्येत्। धन्यवादः।